शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरघोरसिगा भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमततीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्र रुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम भूतै महद्भिर्य इमा पुरो विभुर्निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिकेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः अधः सप्तमोऽध्यायः राज उवाच कस्य खेदो परित्यक्ता आचार्येणात्मनः सुराका एतदा चक्ष्व भगवन् शिष्याणामक्रमं गुरौ श्रीशुक उवाच इन्द्रस्त्रीभुवन्नैश्वर्यम् अधोलङ्घितसत्पदः मरुद्भिर्वसुभिरुद्रैः आदित्यैर्ऋषुभिर्नृप विश्वेशदेवैश्च साध्यैश्च नासत्यभ्यां परिश्रितः सिद्धचारणगन्धर्वैर्मुनिभिर्ब्रह्मवादिभिः विद्याधराप्सरोभिश्च किन्नरैः पदगोरकैः निषेव्यमाणो मखवन् स्तूयमानश्च भारत उपगीयमानो ललितमास्थान् आद्यासनाश्रितः पाण्डुरेणादपत्रेण चन्द्रमण्डलचारुणा युक्तश्चान्यै पारमष्टैर्चामर्यवजनादिभिः विराजमानपौलोम्या सहार्दासनया भृशं स यदा परमाचार्यं देवानामात्मनश्चः नाभ्यनन्दत सम्प्राप्तं प्रत्युदानासनादिभिः वाचस्पतिं मुनिवरं सुरासुर नमस्कृतं नो च चालासनानिन्द्रः पश्यन्नपि सभागदं ततो निर्गत्य सकसा कविराङ्गिरस प्रभुः आययौ स्वगृहं तृष्णीं विद्वान् श्रीमदविक्रियम् तर्ह्येव पदिबुद्ध्येन्द्रो गुरुखेलनमात्मनः गर्कयामास दसदिः स्वयमात्मानमात्मना अहो पदं मम साधु कृतं वै भद्रबुद्धिना यन्मयैश्वर्यमत्तेन गुरु सदसि कात्कृतः को गृत्येत् पण्डितो लक्ष्मीं त्रिभिष्टपपदरेऽपि ययाहमासुरं भावं नीतोऽद्य विबुधेश्वरः ये पारमेष्ट्यं दिशन्नम् अधितिष्ठन्न कञ्चन प्रत्युत्तिष्ठेदिति ब्रूयुर्धर्मं तेन परं विदुः तेषां कुपददेष्टॄणां पददां तमसि ह्यदः ये श्रद्धध्युर्वजस्ते वै मञ्जन्त्यस्मप्लवाहिव अहा अधाकमराचार्यम् अगाधधिषणं द्विजं प्रसादयिष्ये निषटः शीर्ष्णा तच्चरणं स्पृशन् एवं चिन्तयतस्तस्य मखो नो भगवान् गृहात् बृहस्पतिर्गदो दृष्टां गदीमध्यात्ममायया गुरोर्नादिगदः संज्ञान् परीक्षन् भगवान् स्वराट् ध्यायन् धियासुरैर्युक्तः शर्मणा लब्धदात्मनः तच्छ्रुत्वैवासुरा सर्व
आश्रित्य उशनसम्पदं देवान् प्रत्युद्यमं चक्रुर्दुर्मदा आदतायिनः तैर्विसृष्टेषुद्भिस्तीक्ष्णैर्निर्भिष्णां गौरुबाहवः ब्रह्माणं शरणं जग्मुः सखेन्द्रानतकन्धराः तांस्तदाभ्यर्थितान् वीक्ष्य भगवानात्मभूरजः कृपया परया देव उवाच परिसान्त्वयन् ब्रह्म उवाच अहो बद सुरेश्रेष्ठा ह्यभद्रं वकृतं महत् ब्रह्मिष्टं ब्राह्मणं दान्तम् ऐश्वर्यानाभ्यनन्दद तस्यायमनन्यस्यासील् परेभ्यो वः भवः प्रक्षीणेभ्यः स्वर्वैरिभ्यः समृद्धानां च यत्सुराकां मघवन्द्विषद पश्य प्रक्षीणान् गुर्वदक्रमात् सम्प्रत्युपचितान् भूयः काव्यमाराध्य भक्तिदः आदधीरन्निलयनं ममाभिभृगुदेवदाः त्रिभिष्टभं किं गणयन्त्यभेद्य मन्द्रा भृगुणामनुशिक्षितार्थाः न विप्रगोविन्द गवीश्वराणां भवन्त्यद्भद्राणि नरेश्वराणां तद्विश्वरूपं भजदाशु विप्रं तपस्विनं ताष्ट्रमदात्मबन्धं सभाजितोर्तान् स विदास्य देवो यदि क्षमिद्यद्मुदास्य कर्म श्रीशुक उवाच तयैव मुदिता राजन् ब्रह्मणा विगतज्वराः ऋषीन् त्वाष्ट्रमुपव्रज्य परिष्वज्येदमब्रुवन् देवा ऊजुः वयं ते दिदय प्राप्ता आश्रमं भद्रमस्तु ते कामसम्पाद्यतां तात पितॄणां समयोजितः पुत्राणां हि परो धर्मः पितृशुश्रूषणं सदाम् अभिपुत्रपदां ब्रह्मन् किमुद ब्रह्मचारिणाम् आचार्यो ब्रह्मणो मूर्तिः पिता मूर्तिः प्रजापतेः भ्राता मरुत्पदेर्मूर्तिर्माता साक्षाक्षितेस्तनुः दयाया भगिनी मूर्तिर्धर्मस्यात्मातिथि स्वयम् अग्नेरभ्यागतो मूर्तिः सर्वभूतानि चात्मनः तस्मात् पितॄणामार्तानाम् आर्तिं परपराभवं तपःसापनयं स्ताद सन्देशं कर्तुमर्हसि प्रणीमकेतोपायाध्यायं ब्रह्मिष्टं ब्राह्मणं गुरुं यदाञ्जसा विज्येक्षामः सपत्नां स्तव तेजसा न गर्हयन्ति ह्यर्थेषु यविष्टाङ्क्रभिवादनं छन्दोभ्योऽन्यत्र न ब्रह्मन् वयो ज्यैष्ठ्यस्य कारणम् ऋषिरुवाच अभ्यर्थितः सुरगणैः पौरोहित्ये महातपाः सविश्वरूपस्थानाः प्रसन्नश्लक्ष्णया गिरा विश्वरूप उवाच विगर्हितं धर्मशीलै ब्रह्मवर्च उपव्ययं कथं नु मद्विदो नाद लोकेशैरभियाचितं प्रत्याख्यासदि तच्छिष्यः स एव स्वार्थ उच्यते अकिञ्चनानां हि धनं शिलोञ्जनं तेनेक निर्वर्तित साधु सत्क्रियः कथं विगर्ह्यं नु करोम्यधीश्वराः पौरोदसं हृष्यति येन दुर्मदिः तदापि न प्रतिभूयां गुरुभिः प्रार्थितं कियत् भवतां प्रार्थितं सर्वं प्राणैरर्थैश्च साधये श्रीशुक उवाच तेभ्य एवं प्रतिश्रुत्य विश्वरूपो महातपाः पौरोहित्यं वृतश्चक्रे परमेण समाधिना सुरद्विषां श्रियं गुप्ता मौशनस्याभिविद्यया अचिद्यादान् महेन्द्राय वैष्णव्या विद्यया विभुः यया गुप्त सहस्राक्षो जिज्ञे सुरच्चमुर्विभुः तां प्राकः स महेन्द्राय विश्वरूप उदारदीः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे सप्तमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द थैंक यू।